कृष्ण हरे कृष्ण हरे कृष्ण हरे हरे राम हरे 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 राम राम हरे राम राम हरे राम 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 हरे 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 कृष्ण हरे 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 कृष्ण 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 हरे कृष्ण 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 हरे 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 राम राम हरे हरे राम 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 हरे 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 कृष्ण कृष्ण हरे हरे कृष्ण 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 हरे कृष्ण हरे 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 राम हरे हरे राम राम हरे राम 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 Shall we start, Mataji? Swati Mataji. Supriti Mataji can lower your hand. Your department head will unmute you during when your shloka comes. Hare Krishna, co-host. This one, Swati Mataji, you're there? Swati Mataji, Hare Krishna. yes, Hare Krishna. We can start, Mataji. 1 minute. I'll just wanted to confirm whether you're there or not. Yeah. 1 minute. I'll just open my PDF. Mataji, if you want to take, you can also take. No problem, Mataji. Yes. As usual, आपका turn है ना, आप कर लीजिए. अब अच्छा ही करते हो. मंगलाचरण. Hare पहला Krishna. गीता महात्म्य करते हो. मंगलाचरण ना माताजी. First what Yeah, you take? Mangalacharan. मंगलाचरण. Okay. Mangalacharan. Yeah. हाँ ठीक. Yes. Sri Radha Govind Temple ISKCON Mangaluru welcomes you all on this Ekadashi Bhagavad Gita 700 Shloka recitation. All glories to disciplic succession founder Acharya, His Divine Grace A.C. Bhaktivedanta Swami Srila Prabhupada ki jai, His Holiness Jai Pataka Guru Swami Guru Maharaj ki jai, and Temple President His Grace Namanishta Das Prabhu ji ki jai. Starting with Mangalacharan. Om Ajnanatimirandhasya Jnananjana Shalakaya Chakshurunmilitam Yena Tasmai Sri Gurave Namaha. Sri Chaitanya Manobhishtam Sthapitam Yena Bhutale Swayam Rupa Kadamayam Dadati Swapadantikam Vandeham Sri Guru Sri Utapadakammalam Sri Gurum Vaishnavauscha Sri Rupam Sagrajatam Sagana Raghunathanvitam Tam Sajivam Sadvaitam Savadutam Parijana Sahitam Krishna Chaitanya Devam Sri Radha Krishna Padan Sagana Lalita Sri Vishakhan Vitauscha He Krishna Karuna Sindhu Dinabandho Jagatpate Gopesh Gopika Kanta Radha Kanta Namostute तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः नमः विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमती भक्तिवेदान्त स्वामिनीति नामिने नमस्ते सरस्वते देवे गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्य देशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे भगवत गीता महात्म्य बाय आदि शंकराचार्य टेक्स्ट 1 गीता शास्त्रमिदं पुण्यं य पठेत् प्रयतः पुमान् विष्णोः पदम् अवाप्नोति भयशोकादिवर्जितः
One who with a regulated mind recites with devotion the Bhagavad Gita, scripture, which is the bestower of all virtue, will attain to a holy abode such as Vaikuntha, the residence of Lord Vishnu, which is always free from the mundane qualities based on fear and lamentation. Hare Krishna. Text 2. गीताध्यायनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्म कृतानि च. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. Hare Krishna. मलिनेर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्भसि स्नानं संसारमलनाशनम्. One may cleanse himself daily by taking a bath in water, but if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Hare Krishna. Text 4. गीतासु गीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literature, and especially because it is spoken by the Supreme Personality of Godhead. Hare Krishna. Text 5. Bharatamrita sarvasvam Vishnurvaktradvinisrutam Gita Gangodakam pitva Punarjanmana vidyate. By drinking the Ganges water of Gita, the divine quintessences of the Mahabharata, emanating from the holy lotus mouth of Lord Vishnu, one will never take rebirth in the material world again. In other words, by devotionally reciting the Gita, the cycle of birth and death is terminated. Hare Krishna. सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्. All the Upanishads are like a cow, and the milker of the cow is Lord Sri Krishna, the son of Nanda. Arjuna is the calf, the beautiful nectar of the Gita is the milk, and the fortunate devotees of fine theistic intellect are the drinkers and enjoyers of that milk. Hare Krishna. Text 7. एवं शास्त्रं देवकीपुत्र गीतम् एको देवो देवकीपुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा. There need be only one holy scripture, the divine Gita sung by Lord Sri Krishna, only one worshipable Lord, Lord Sri Krishna, only one mantra, his holy names, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, and only one duty, devotional service unto that supreme worshipable Lord, Sri Krishna. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna. Thank you very much. Mataji, can we start? Yes, you can start, Mataji. Yeah. Hare Krishna. Srimad Bhagavad Gita, Chapter 1. Dhritarashtra uvacha dharma kshetre kurukshetre samaveta mamaka pandavaschaiva kim akurvata Sanjaya. Sanjay uvacha
दृष्ट्वा तु पाण्डवानीकं वयुद्धं दुर्योधनस्तदा आचार्यमुपसङ्गम्ये राजा वचन अब्रवीत्। पश्चात् पाण्डुपुत्राणाम् आचार्यमहितं च मुन् वयुद्धं द्रुपदपुत्रेण तव शिष्येन धीमता। अत्र सूरा महेश्वासा भीमा अर्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः। दृष्टकेतु चेकितानः काशीराजश्च वीर्यवान् पुरजित्कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः। युद्धमन्युश्च विक्रान्तः उत्तमौजश्च वीर्यवान् सुभद्रो द्रौपदेयाश्च सर्व एव महारथः। अस्माकं तु विशिष्यस्ते तन्निबोधा द्विजोत्तमः नायका मामसेनश्च संग्राता तन्बृंविते पवन भीष्मश्च कर्णश्च कृपश्च संहितं जयः अश्वत्थामा विकर्णश्च सौमदत्तस्तथैव च अन्यश्च बवः शूर्यो मद्दर्तात् व्यक्तजीवितः ज्ञानशास्त्रप्रहरणाः सर्वयुद्धाविशीरदः अप्रयाप्तं तदस्माकं बलं भीमाभिरक्षितां प्रयतात्मा इदं तेषां बलं भीमाभिरक्षिताम्। Hare Krishna, 11 to Hare 20. Krishna Mataji. Yes, Mataji. Shloka 1.11 अयनेषु च सर्वेषु यथा भागम् अवस्थिताः भीष्मम् एवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनदयोच्छ्यै शङ्खं दध्नौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पवनान् खगोमुखाः सहस्यैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवाश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दध्नौ महाशङ्खं भीमकर्मावृधो वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषोदार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो अभ्यनुनादायन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदम् आह महीपते। Hare Krishna, next. English department. English department head. Aishwarya Mataji. Radhika Please Vallavi unmute. Mataji, I have unmuted you. Please start, Mataji. हरे कृष्ण माताजी। अर्जुन उवाच सेनयो उभयो मध्ये रथं स्थापयामि अच्युत युद्धवित्तं निरीकेशम् अहं युद्धोकामवस्थितं कार्यमाया सहायोद्धाम् आसिम्रनं समुद्धयाम् योत्समन्मम् अवेक्षहं ये अति अत्र समागता धृतराष्ट्रास्य दुर्बुद्धि युद्धे प्रिय चिकीर्षवः संजय उवाच एवं युक्तो ऋषिकेशो गुडाकेशः भारता सेनयो उभयो मध्ये रथोत्तमम् भीष्मद्रोणा प्रमुखाः सर्वेषां च महीकृतम् उच्चवा पार्थ पश्यन्ति सामवेतान् कुरुनित तत्र अपश्यते शिष्टान् पार्थापित्रान् अथा पितामहान् आचार्यान् मुतुलान् भ्रात्रान् पुत्रान् पौत्रान् सखीं तथा सावसूरान् शूद्रः चैव सेनयो उभयोरपि
तन् समीक्षान् स कौन्तेय सर्वान् बान्धन् अविस्थितान् कृपया पर्यवस्थितो विषीदान् इदम् अब्रवीत् अर्जुन उवाच दृष्ट दृष्ट दृष्टवेमान् स्वजन् कृष्ण युयुत्सां सम्युपासितं सिद्धान्त मम गात्राणि मुखां च पारिषु सिद्ध्यति। Hare Krishna Mataji, continue. हरे कृष्ण हरे कृष्ण। सॉरी माता जी। वैप्युस्थ च शरीरे मे रोमहर्ष च यजते गाण्डीव समस्तहस्त त्याक्यौ च परिधायते न च शक्नोमि अवस्थितं ब्रह्मवित्तं च मे मनः निमितानि च पश्यामि विपरीतानि केशव। हरे कृष्ण। हरे कृष्ण माताजी। न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा काङ्क्षितं नो Hare Krishna. राज्यं भोगा सुखानि च Hare Krishna. त Harshali इमे Mataji. वस्थिता युद्धे पितरः पुत्रः तथैव च पितामहः। Hare हरे Krishna. कृष्ण माताजी। Yeah, your voice is breaking, Mataji. Is it Some clear now network issue. माताजी? Now it's clear. Hear me now? हरे Yeah, कृष्ण। yes, Mataji. Continue. किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्रः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्याला सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हतोः किं नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स बान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यपेतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रदोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मिन्न वर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिः जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। Rupa Mataji, Hare Krishna. Mataji, not able to hear you. Hare Krishna. No, Mataji, you're not audible. Can backup team take up till she fixes her line? Chitra Am I Mataji. audible now? Yes, Yes, Mataji, yes. you're audible now. Yes, Mataji. Okay, That's right. Mataji, I'll start. Sankaro narakayaiva kulagnaनां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः।
उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीति अनुशुश्रुम अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्य सुखलोभेन हन्तुं स्वजनमुद्यतः यदि माम् अप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवम् उक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Krishna, Hare Krishna, Hare Krishna Rama, Krishna, Rama Hare Rama, Hare, Hare Rama Hare, Rama, Rama Hare Rama. नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम श्री परमात्मने नमः। द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मदम् इदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिं करम् अर्जुन क्लैब्यं मा स्म गमः पार्थ नैतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजारावरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके हत्वार्थकामांस्तु गुरु निहैव भुञ्ज्य भोगान् रुधिर प्रदिग्धान् न चैतद्विद्मः कतरन्नो गर्यो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामस्तेव स्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढ चेताः यश्रेयः स्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यान् यच्छोकमुच्छोषणम् इन्द्रियाणाम् अवाप्य भूमावसपत्नं रुद्धं राज्यं सुराणाम् अपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषिदन्निदं वचः। श्रीभगवानुवाच असोचानन्वचोवशोचस्त्वं प्रज्ञावादांश्च भाष्यसे गतासून् अगतासंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमापायिनो अनित्यास्तां स्थितिक्षस्व भारत यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःख सुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वनन्योस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि
येन सर्वम् इदं ततं विनाशम् अव्ययस्यास्य न कश्चित् कर्तुम् अर्हति अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः अनाशीनो प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेत्ति हन्तारं यच्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनमजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्ण अन्यानि संयाति नवानि देहि नैनं छिन्दति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयम् अदायोऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतः स्थाणुर् अचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम् उच्यते तस्माद्देवं विदित्वैनं नानुशोचितुम् अर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुम् अर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मात् अपरिहार्यर्थे न त्वं शोचितुम् अर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैनं मन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुम् अर्हसि स्वधर्मम् अपि चावेक्ष्य न विकम्पितुम् अर्हसि धर्म्याद्धियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धम् ईदृशम् अथ चेत्त्वम् इमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां संभावितस्य च कीर्तिर्मरणाद् अतिरिच्यते भयाद्रणादुपरतं मंस्यन्ते त्वां महारथः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्य वादांश बहुन् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किं हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महिं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि एषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखायनन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्य विपश्चितः
वेदवादरताः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्य गतिं प्रति भोगैश्वर्य प्रसक्तानां तया परतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावान् अर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्म फल हेतुर्भुर्मा ते संगो स्वकर्मणि योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्य सिद्ध्योः समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तांसि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगम् अवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधीः किं प्रभाषेत किमासीत व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामांस् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वितरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहस्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मोऽङ्गानिव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वश हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयान् इन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयत शान्ति अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनो नो विधीयते तदस्य हरति प्रज्ञां वायुर्नावम् इवाम्भसि
तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणम् अचलं प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् त्वद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् उमांशरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमूयते स्थित्वा स्यान् मन्तकालेऽपि ब्रह्मनिर्वाणं पृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे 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 कृष्ण कृष्ण हरे कृष्ण हरे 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 राम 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 हरे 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 राम हरे राम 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 हरे हरे कृष्ण हरे कृष्ण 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 हरे हरे राम हरे राम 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 हरे हरे कृष्ण हरे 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 राम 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 Yes, Tamil department, Hare Krishna. हरे कृष्ण माताजी Hare Krishna. बपिता माताजी हरे कृष्ण You can हरे co-host कृष्ण the माताजी स्टार्ट பண்ணட்டுமா Hey. माताजी Yes, ma'am. स्टार्ट பண்ணுங்க यस माताजी हरे कृष्ण माताजी 1 minute, ओम Mataji. नमो भगवते Manimegla Mataji. वासुदेवाय Hare Krishna. Hare Krishna. Manimegla Mataji. Hare Krishna. Manimegla Mataji. हरे कृष्ण माताजी மாதாஜி நீங்க கோஹோஸ்ட் பண்ணிடுங்க யாரோட டர்ன் வருதோ அவங்களோட நீங்க ओके ओके माताजी நான் பண்ணிடுறேன் माताजी ओके माताजी हरे कृष्ण माताजी हरे कृष्ण माताजी ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम श्री परमात्मने नमः श्रीमद्भगवद्गीता अध तृतीयोऽध्यायः अर्जुन उवाच जायसे चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि कोरे मान् नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तथैव वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नख ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जादुदिष्टत्य कर्मकृत् कार्यध्येयवशः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसः स्मरान् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस उच्यते यस्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियकर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्म ज्यायो यकर्मणः शरीर यत्र विच्यते न प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञ प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन विष्यत्वं येष वोऽस्तिष्ठकामधुक् हरे कृष्ण माताजी देवान् भवदेनाने देव भावयन्तु वाह परस्परं भावयन्तः श्रेयः परम् अवाप्य सदः इष्टान् भोगान् हि वे देवा दस्यन्ते यज्ञभाविदाः हरे कृष्ण
यज्ञाशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुज्ञते त्वगं पाप ये पसन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यात् अन्न सम्भवः यज्ञात् भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मेन्द्रभवं वित्ति ब्रह्माक्षर समुद्भवम् तस्मात् सर्वकदं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं पर्वदिदं चक्रं नानुवर्धयदीयः आगयुरिन्द्रिया रामो मोहं पार्थ स जीवति यस्त्वात्मधिर्येवस्य तात्मतत्त्रुवश्च मानवः आत्मन्य एव सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतो नार्दो नाकृतेनः कश्चन न चास्य सर्वभूतेषु कश्चित्तादव्यप्यास्परयः तस्मात् असक्तः सददां कार्यं कर्म समाचर असक्तो काचरन् कर्म परम् आप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनका यदाह लोकसङ्ग्रहम् एवापि संशयन् कर्तुमर्हसि। हरे कृष्ण माताजी। हरे कृष्ण माताजी। यत्यथा सरति श्रेष्ठस्तत्तदेवेतरो। हरे कृष्ण माताजी। हरे कृष्ण माताजी कंटिन्यू பண்ணுங்க மாதாஜி यत्यथा सरति श्रेष्ठस्तत्तदेवेतरो जनः स यत्प्रमाणं गुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव स कर्माणि यदि ह्यहं न वर्धेयं जातु कर्मण्यतन्त्रितः मम वर्धमानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सीदेयुरिमे लोका न कुर्यां कर्म सेतहं सङ्ग्रहस्य स कर्ता स्यामुपहन्यामिमा प्रजाः सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्यात् विद्वांस्तथा सक्तश्चिकीर्षलोक संग्रहम् न बुद्धिभेदं जनयेद ज्ञानं कर्म संकिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तसमाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति यन्मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सञ्जते प्रकृतेर्गुणसम्मूढा सञ्जते गुणकर्मसु तान् कृत्स्नवितो मन्तान् कृत्स्नविन्न विशालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। हरे कृष्ण माताजी। हरे कृष्ण माताजी பானுப்பிரியா மாதாஜி ஹேண்ட் ரைஸ் பண்ணுங்க மாதாஜி பானுப்பிரியா மாதாஜி हरे कृष्णा। हरे कृष्णा பானுப்பிரியா மாதாஜி। हरे कृष्णा மாதாஜி ஹேண்ட் ரைஸ் பண்ணிருக்கேன். உங்களை கோர்ஸ் பண்ணியாச்சு மாதாஜி, கண்டினியூ 31 நேம்ல. ஓகே மாதாஜி. ईमे मदं हितं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वयेतत् अभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् अचेतसः शत्रुषं चेष्टते स्वस्या प्रकृतेर्नानवान् अपि प्रकृतिं यान्ति भूतानि
निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थ रागौ वेषव्यवस्थितौ द्यौ न वशम् आगच्छेत् द्यौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्व अनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अत केने प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन् अपि वार्ष्णेय बलात् इव नियोजितः श्रीभगवान् उवाच कामयेषे क्रोधयेष रजो गुणसमुद्भवः महाक्षणो महापाप्मा विद्येनं हिगवैरिणम् धूमेनाव्रियते वह्निः यथा दर्शो मलेन च यतोऽल्पेनावृतो गर्भस्तथा तेनेदम् आवृतं ज्ञानयेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धि अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानम् आवृत्य देहिनम् तस्मात् त्वम् इन्द्रियान् यादौ नियम्य भरतर्षभ पाप्मानं प्रजहिह्येनं ज्ञानं विज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानम् आत्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण हरे राम हरे राम हरे हरे कृष्ण हरे कृष्ण हरे हरे राम हरे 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 कृष्ण Hare Krishna. प्रभु जी Hare Krishna. हरे कृष्ण माता स्टार्ट Yes, Prabhuji. ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम श्री कृष्ण परमात्मने नमः अध चतुर्दशाध्यायः दिव्यज्ञानमु श्री भगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विनस्वान् मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्ट परन्तप स एवायं मया तेद्य योगं प्रोक्त पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद् विजानीयम् त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन् अव्ययात्मा भूतानि महेश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवामि आत्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे
जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सो अर्जुन। वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञान तपसा भूता मद्भावमागताः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः। तस्य कर्तारमपि मां विद्य कर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा। इति मां योऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे अशुभात्। कर्मणो ह्यपि बोद्धव्यं च विकर्मणः। अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्यः कर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत्। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः नानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः। कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। श्रीदेवी माताजी हरे कृष्ण प्लीज। हरे कृष्ण। निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञयाचरतः कर्म समग्रं प्रविलीयते। ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति। श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति। शब्दादीन् विषयानन्या इन्द्रियाग्निषु जुह्वति। सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगग्नौ जुह्वति ज्ञानदीपिते। द्रव्ययज्ञास्तपोयज्ञाः योगयज्ञास्तथा परे स्वाध्याययज्ञानयज्ञाश्च यतयः संसितव्रताः। अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः। अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदः यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनं। नायं लोकोऽस्त्वयज्ञस्य कुतोऽन्यः कुरु सत्तम। एवं बहुविधा यज्ञा वितता ब्राह्मणो मुखे कर्मज्ञानविदित्तान् सर्वान् एवं ज्ञात्वा विमोक्षसे। श्रेयान् द्रव्यमयज्ञानं सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपज्येक्षन्ति ते ज्ञानं
ज्ञानिन सत्त्वदर्शिनः यत्नात्वा पुनर्मोहम् एवं यन्यसि पाण्डव येन भूत्वा भूतान्यशेषेण द्रक्ष्यास्मात् न धूमयि अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृतमः सर्वज्ञानं प्लवेनैव वृजीनं सन्तरिष्यसि यथैतांसि समिद्धोऽग्नि भस्मात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्संयम योग संसिद्धि कालेनात्मनि विन्दति श्रद्धवान् लभते ज्ञानं तत्परः संशयेन्द्रियः ज्ञानं लब्ध्वा परं शान्तिम् अचिरेण गच्छति अग्नश्च श्रद्धधानश्च संशयात्मा विनिश्यति नायं लोको स्थिते न परो न सुखं न संशयात्मनः योग संशस्त कर्माणं संचिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं कुतस्तं ज्ञानसीनात्मनः चित्तैनं संशययोगम् अतिष्ठ भारत इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः। हरे कृष्णा हरे कृष्ण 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 हरे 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 राम राम हरे हरे कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण कृष्ण हरे हरे हे राम राम हरे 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 कृष्ण। हरे कृष्ण गुजराती विमला माता जी। Yes, yes, Hare Krishna Mataji. Hare Krishna Komalangi Mataji, start. हरे कृष्ण माताजी दंडवत प्रणाम। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। इति परमात्मने नमः। अथ पंचमो अध्यायः। श्री अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संससि यश्रेय इति योरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकरा भुवो तयोस्तु संन्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगो पृथक् बाला प्रवदन्ति न पण्डिताः एकमया स्थितः सम्यक् गुह्यर्यो विदते फलम्। यत्साङ्ख्येह प्राप्तये संस्थान् तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तु मयो गतः योगयुक्तो मुनिर्ब्रह्म न च चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तः मन्येत तन्वित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्नन् गच्छन् स्वपन् स्वशन् प्रलपन् विसृजन् गृह्णन् निमिषन् अपि इन्द्रियाणि इन्द्रियर्थेषु वर्तन्ते इति धारयन् ब्राह्मणादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन
पद्मपत्रमिवाम्भसा। हरे कृष्ण। कायेन मनसा बुद्ध्या केवलेन्द्रिय कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कर्मकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। नादते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तज्ज्ञानं येषां नाशीतमात्मनः तेषामादित्वज्ञानं प्रकाशयति तत्परम्। तद्बुद्धयस्तदात्मनः तन्निष्ठास्तत्परायणः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषः। विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिति शृणि चैवश्च पाके च पण्डिताः समदर्शिनः। ह्यैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थितः। न प्रह्येष्यत् प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः। हरे कृष्ण माताजी। हरे कृष्ण। ब्रह्मस्पर्शे स्वसक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखं क्षयं श्रुते। ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः। शक्नोति हेवयं सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः। योऽन्तः सुखनन्तारारात्मस्तथान्तज्योतिरेव स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति। लभन्ते ब्रह्मनिर्वाण ऋषयः क्षीणकल्मषा छिन्नद्वेधायतात्मानः सर्वभूतहिते रता कामक्रोधविमुक्तानां यतीनां यतचेतसा अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां। स्पर्शान् कृत्वा बहिर्बाह्यांश्च शुषेरवान्तरे भ्रुवोः प्राणापानौ समो कृत्वा नासाभ्यन्तरचारिणो यतेन्द्रिययमनो बुद्धिर्मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधो यः सदा मुक्त एव स भोक्तारां यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मा शान्तिमृच्छति। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्ण अर्जुन संवादे कर्मसन्न्यासयोग नाम पंचमो अध्याय सम्पूर्णम्। हरे कृष्ण हरे कृष्ण हरे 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 राम कृष्ण राम कृष्ण राम हरे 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 राम हरे राम कृष्ण हरे कृष्ण राम राम हरे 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 राम कृष्ण राम हरे राम राम हरे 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 राम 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 हरे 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 राम हरे राम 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 हरे हरे राम हरे कृष्ण हरे हरे कृष्ण हरे राम राम हरे राम हरे हरे राम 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 हरे हरे। Tamil department, Hare Krishna. Hare Krishna, Tamil हरे कृष्ण department. माताजी। पुष्पा माताजी हरे कृष्ण। हरे कृष्ण माताजी। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय।
ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परमात्मने नमः। अथ षष्ठोऽध्यायः आत्मसंयम योग नामः। हरे कृष्ण माताजी। श्री भगवानुवाच अनाश्रित कर्म फलं कार्यं कर्म करोति यः स सन्यासी च योगी च न निरग्निर्न सक्रियः यं सन्यासं विधि प्राहुर्योगं तं विद्धि पाण्डव न कै असन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरूरुषोर्मुणोर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव समकारणमुच्यते यथा हीनेन्द्रियातेषु न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते आत्मानम् अवसादयेत् आत्मैवज्ञ आत्मनो बन्धुर् आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनातितः अनात्मनस्तु शत्रुत्वे वर्तेदात्मैव शत्रुवत् जिदात्मनः प्रसादस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तदा मानवमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विदितेन्द्रियः युक्त उच्यते योगी समलोष्टास्य काञ्चनः शुक्रोन्मित्राय उदासीन मध्यस्थत्वेष बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यदचित्तात्मा निराशीरवरिग्रहः। हरे कृष्ण माताजी। हरे कृष्ण माताजी। सुसौधे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात् उच्छ्रितं नादिनीशं शैलाजिन कुशोत्तरं तत्रैकाग्रं मनः कृत्वा यदत्यद चित्तेन्द्रियक्रियः यासेन युञ्ज्यात् योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयन् अचलं शिरः सम्प्रेक्ष्य नासिकाग्रं त्वं दिशस्थानवलोकयन् प्रसन्नात्मा विगिदभीत् ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तो युक्त आसीद मत्परः युज्यन् एवं सदात्मानं योगी नियत शान्तं निर्वाण परमां मत्संस्थाम् अधिगच्छति नाट्य स्तनस्तु योगोस्ति नचैकान्तम् अनस्नतक न चादि स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहार विकारस्य युक्तश्रेष्ठस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन् एवावतिष्ठते निःस्पृह सर्वकामेभ्यो युक्त उच्यते तथा यथा दीपो निवादस्तो नेङ्क्ते शोभमां मृदा योगिनो यदचित्तस्य युज्यते योगम् आत्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र सैवात्मनात्मानं पश्यन् आत्मनि दृश्यति। हरे कृष्ण। हरे कृष्ण माताजी। धनलक्ष्मी माताजी। धनलक्ष्मी माताजी। माताजी படிக்கவா माताजी? படிங்க மாதாஜி. அவங்க இருக்காங்க, நான் படிங்க हरे மாதாஜி. कृष्ण माताजी। सुखमाप्यन्ति गय्यत्तत् बुद्धिग्राहयमदीन्द्रियं वेति यत्र न चैवायं
स्थितश्चलति तत्त्वदः यल्लब्ध्वा चापरल्लाभं मन्यदेनातिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तद्विद्या दुःखसंयोग वियोगसञ्चितं न निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामांस् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियक्रामं विनियम्य समन्ततः शनैरुपरमेत् बुद्ध्या धृति गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यदो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वशन्नयेत् प्रशान्तमनसं ह्येनै योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं तथात्मानै योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। हरे कृष्ण माताजी। हरे कृष्ण माताजी। पढ़ेंगे माताजी। हरे कृष्ण। सर्वभूतस्थितै यो मां भजत्येकत्मवास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपं येन सर्वत्र समं पश्यति योऽर्जुन सुखौ वा यति वा दुःखं स योगी परमो मतः। अर्जुन उवाच योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि सञ्चलत्वा स्थितिं स्थिरां सञ्चलं महिमनः कृष्ण प्रमाति बलवद्दृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहञ्चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः। अर्जुन उवाच अयति श्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं काङ्कधिं कृष्ण गच्छति कच्चिन्नोपय विप्रष्टश्चिन्नाप्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पति एतन्मे संशयं कृष्ण चेतुमर्हस्य शेषतः त्वतन्यः संशयस्यास्य चेता न ह्युपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। हरे कृष्ण माताजी। प्रणाम माताजी। हरे कृष्ण। प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः सुसीनां श्रीमतां केहे योगभ्रष्टो अभिजायते अथा वा योगिनामेव कुले भवति धीमतां ये दत्ति दुर्लभतरं लोके जन्म यतीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं
यददे च ततो भूयः संसिक्तो गुरुनन्दन पूर्वाभ्यासेन तेनैव क्रियते ह्यवसो अभीसः जिज्ञासुरपि योगस्य सप्त ब्रह्मादिवर्तते प्राप्यत्नात्यदमानस्तु योगी संसुतकिल्पिषः अनेकजन्म संसितस्ततो याति परां गतिम् तपस्विभ्यो अधिको योगी ज्ञानिभ्यो अभिमतो अधिकः कर्मिभ्यो अधिको योगी तस्मात् योगी भवार्जुन योगिनाम् अभि सर्वेषां मत्करेणान्तरात्मनः श्रद्धावान् भजते यो मां समे युक्ततमो मतः हरे कृष्ण माताजी ओम तत्सत् हरे कृष्ण ओम तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। हरे कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण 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 हरे राम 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 हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण माता जी। थैंक यू மணிமேகலை மாதாஜி இல்லையோ? हरे कृष्ण माताजी அன்மியூட் பண்ணலையே மாதாஜி, எல்லாரையும் டிவோட்டிஸ் அன்மியூட் பண்ணுமே. ஹரே கிருஷ்ணா. हरे कृष्णा माताजी। எஸ் மாதாஜி, கன்னடம் ಇನ್ನು प्रभामयी माताजी। ಪ್ರಭಾಮಯಿ ಮಾತಾಜಿ. हरे कृष्ण। हरे ಎಸ್ ಮಾತಾಜಿ. अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहंकार इतीयं मे भिन्न प्रकृतिरष्टधा। अपरेयम् इतस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाभावो ययेदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाण्युपधारय अहं कृष्णस्य जगता प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः। प्रणव सर्ववेदेषु शब्दखे पौरुषं नुषु। पुण्यो गन्ध पृथिव्यां च तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं। बुद्धिमतामस्मि तेजस्विनामहम्। हरे कृष्ण। नीलम माताजी। हरे कृष्ण माताजी। माताजी I'm audible right माताजी? Yes. हरे कृष्ण। बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभा। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमयैर्भावैरैभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी हैष्या गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायमेतातरन्ति ते। न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमः
माययापाहृतज्ञाना आसुरं भावमाश्रितः चतुर्विधा भजन्ते मां जना सुकृतिनोऽर्जुन आर्तो जिज्ञासुरार्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यार्थम् अहं स च मम प्रियः उदारा सर्व एवैते ज्ञानी त्वमैव मे मतम् अस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेव सर्वमिति स महात्मा सुदुर्लभः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्ते न्यदेवताः तं तं नियमस्थाय प्रकृत्या नियता स्वया। हरे कृष्ण। हरे कृष्ण। अश्विनी माताजी। माताजी आगे माताजी। यस। हरे कृष्ण। यो यो यां यां तनुक्कत्ता श्रद्धया चितुमिच्छते तस्याचलं श्रद्धं तामेवा विदधाम्यहम् तातया श्रद्धया युक्ता तस्याराधनमीहते लभते च तथा कामान् यैवा विहितान् हितान् अन्तवन्तो फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तां व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावामजानन्तो माममय्य नाहं प्रकाश सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामाजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषा समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप तेषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मादृढव्रतः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदु कृत्य मध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मा साधियज्ञां च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्ता चेतसः। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानविज्ञानयोगो सप्तमोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरे कृष्ण। कृष्ण कृष्ण हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण कृष्ण हरे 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 कृष्ण हरे राम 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 हरे हरे कृष्ण हरे कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा। हरे कृष्ण। ओम श्री परमात्मने नमः। अष्टोऽध्यायः अक्षर ब्रह्म योग नाम। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्त मधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच
अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्ग कर्म संज्ञितः अधिभूतं शरो भाव पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं य प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यज्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यार्पितमनो बुद्धिर्मामे वैश्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविपुराणमनुशासितार मनोरणीया समनुस्मरेद्यः सर्वस्य धातारवचिन्त्य रूप मादित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यज्ञतयो वीतरागः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्याध्यायात्मनः प्राण मास्थितो योगधारणाम् ॐ इत्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यः चेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धि परमां गतः आब्रह्म भुवनालोकः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्त महर्यद्ब्रह्मणो विदुः रात्रियुगसहस्रान्ता ते होरात्रविदो जनाः अव्यक्तादव्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामस एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरागमे परस्तस्मास्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तस्तमाहु परमां गतिं यः प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परपार्थ भक्त्या लभ्यस्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्ति मावृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्ण षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतिहेते जगता शाश्वते मते एकया यात्यनावृत्ति मन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् नियोगी स्मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपोषु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी पदं स्थानमुपैति चाद्यम्
ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्म योग नाम अष्टोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीरसतु शुभं भवतु। हरे कृष्णा हरे कृष्णा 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 हरे हरे राम हरे हरे राम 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 हरे राम हरे हरे कृष्णा हरे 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 राम हरे हरे राम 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 हरे राम राम हरे हरे कृष्णा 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 Puja Mataji. Is shaking hand. Meenal Mataji. ओम न हरे कृष्ण श्रील प्रभुपाद की जय। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः। श्री भगवान् उवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानो विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रम् इदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धधानः पुरुषा धर्मस्यास्य परन्तप अप्राप्यमान् निवर्तन्ते मृत्युसंसारवर्त्मनि। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मान्तानि कर्माणि निमग्नन्ति धनञ्जय। उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम्। मोघाशामोघकर्माणो मोहज्ञानाविचेतसः राक्षसीम् आसुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ दैवीं प्रकृतिम् आश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ने यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्। अहं क्रतुरहं यज्ञस् स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहम् अग्निरहं हुतम् पीताहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रम् ओंकार रुक्साम यजुरेव च। हरे कृष्ण। हरे कृष्ण माता जी। हरे कृष्णा। कौन है नेक्स्ट? पूजा माताजी है क्या? हाँ, who is next? I don't know. Actually, Puja Mata ji is the main host. Shall I continue? एक मिनट माताजी। पूजा माताजी हरे कृष्णा। Yeah, Hare Krishna Mataji, make Saili Mataji. Saili Bhalera Mataji, she has raised the hand Mataji. Hare Krishna. हरे कृष्णा। Yes माताजी, continue. हरे कृष्ण। गतिर्भर्ता प्रभु साक्षी निवास शरण शरण सुहृद प्रभव प्रलय स्थानम
निधानं बीजमव्ययम् तपास्यहमहं वर्षं निगृहान्मृत्सजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मामसोमाप पूतपापा पूतपापा यज्ञैरिष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति द्विविद्वेव भोगान् ते तं भुक्ता स्वर्गलोकं विशालं क्षीणपुण्यमर्तलोकं विशन्ति एवं त्रैधर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्यास्यन्त चिन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्त्या यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनात्तश्च वन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेजा यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पफलं तोयं यो मे भक्त्या प्रयश्चति तदहं भक्त्युप्रवृत्तम् अनाश्मि प्रयतात्मनः यत्करोषि यज्ञासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत्सु दुराचारो भजते मामनन्यभाक् सुधारेवस्य मन्यस्व सम्यग् व्यस्थितो हि स क्षिप्रं भवति धर्मात्मा शश्वन् शान्ति निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थ व्यपश्रित्य येऽपि स्युः पापयोनः स्त्रियो वैश्यास्तथा शूद्रास्तेऽपि यान्ति परां गतिम् किं पुनर्ब्रह्मणाः पुण्या भक्त्या राजर्षयस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्तैव आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां रोगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्यो योगो नाम नवमोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु हरे कृष्ण राम राम हरे राम कृष्ण हरे हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे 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 राम राम हरे राम हरे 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 राम हरे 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 कृष्ण हरे कृष्ण मीनाक्षी माताजी हरे कृष्ण माताजी प्लीज स्टार्ट चेकिंग
ॐ श्रीकृष्णपरब्रह्मणे नमः। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। न मे विदुः सुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः। यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थेषु सर्वपापैः प्रमुच्यते। बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः। महर्षयः सप्त पूर्वे चत्वारो मनवस्तदा मद्भावा मानसा जाताः येषां लोक इमां प्रजाः। एतां विभूतियोगं च मम यो वेत्ति तत्त्वतः सो विकल्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः। मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामोपयान्ति ते। तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयाम्यात्मभावस्तु ज्ञानदीपेन भास्वताः। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम् आहुस्त्वामृतयः सर्वे देवर्षि नारदस्तदा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्रुतं मन्ये यन्मां वदसि केशव। न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवा स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते। वक्तुमर्हस्य शेषेण दिव्यह्यात्मा विभूतयः याभिर्विभूतिभिर्लोकान् इमान् त्वां व्याप्य तिष्ठसि कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽस्मि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथया तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। श्रीभगवानुवाच अन्तते कथयिष्यामि दिव्या ह्यात्मा विभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थिताः अहमादिश्च मध्यं च भूतनामान्त एव च आदित्यानमहं विष्णुं ज्योतिषां रविरंशुमान् मरीचिर्मारुतामस्मि नक्षत्राणमहं शशि। वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहम् पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्म्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः
उच्चैश्रव समश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पानामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमः संयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्रभृतामहं झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादः प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो धाताहं विश्वतोमुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिश्रीर्वाक्च नारीणां स्मृतिर्मेधा धृतिः क्षमा बृहत्साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं छलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत्स्यान् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तूद्देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम् अथवा बहुनैतेन निज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे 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 राम राम हरे राम राम हरे राम कृष्ण हरे कृष्ण हरे कृष्ण हरे राम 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 हरे हरे कृष्ण कृष्ण हरे हरे Department, Hare Krishna. ॐ नमो भगवते वासुदेवाय अथ एकदशोऽध्यायः विश्वरूपदर्शनयोगः अर्जुन उवाच मदनुग्रहाय परमं गुह्यम् आध्यात्मसन्नितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्ता कमलपत्राक्षा माहात्म्यामपि चाव्ययम् एवमेताद्यतात्मा त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्चक्यं मया द्रष्टुमिति प्रभो योगेश्वरा ततो मे त्वं दर्शयात्मनम् अव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शताशोता सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यद्रष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्तं जगत्कृष्णं पश्याध्यासचराचरं मम देहे गुडाकेश यच्छान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा
दिव्यं ददामि ते चक्षो पश्य मे योगम् ऐश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् माया योगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपम् ऐश्वरम्। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम् दिव्यमाल्याभरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम्। दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भाससस्या महात्मनः। तत्रैकस्तं जगत्कृष्णं प्रविभक्तमनेकदा अपश्य देवदेवस्य शरीरे पाण्डवस्तदा। तथा सा विस्मयाविष्टो हृष्टरोमा धनञ्जया प्रणम्य शिरसा देवं कृताञ्जलिराभाषत। अर्जुन उवाच पश्यामि देवं तव देवदेहे सर्वां ततदिभूतविशेषसङ्गान् ब्रह्माण्डमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वरा विश्वरूपा। किरीटिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समन्तं स्थितानलर्कादितिमप्रमेयम्। त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्यया शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे। अनादिमध्यन्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तं द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वैकेन दिशश्च सर्वा। दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन्। अमीहि त्वां सुरसङ्गविशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वस्ति त्युक्तं महर्षि सिद्धसङ्गा स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः। रुद्रादित्या वसवो ये च साध्य विश्वेश्विनौ मरुताश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे। रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरूपादं बहुधरं बहुदंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथिताः तथाहम्। नभस्पृशं दीप्तमनेकवर्णं व्याताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो। दंष्ट्राकरालानि च ते मुखानि दृष्टैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवासा। अमी च त्वां धृतराष्ट्रस्य पुत्रा सर्वे सहैवावनिपालसङ्घै भीष्मो द्रोणासूतपुत्रास्तथासौ सहस्मदीयैरपि योधमुखे। वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु संदृश्यन्ते चूर्णितैरोत्तमाङ्गे। ममता माताजी हरे कृष्णा। म्यूट। Continue, Mataji. ओके माताजी। नदीनां बहवोऽम्बुवेगा समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्राणि अभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगा तथैव नाशाय विशन्ति लोका तवापि वक्राणि समृद्धवेगा। लेलीहसे ग्रासमाना समन्तात् लोकान् समग्रान् वदनै ज्वलब्धि
तेजो विरापूर्य जगत्समग्रं वासस्तवोग्रा प्रतपन्ति विष्णो आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववरा प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं नहि प्रजानामि तवा प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकाक्षयकृत् प्रवृद्धो लोकान् समहर्तुमिह प्रवृत्ता ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिता प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धं मया एवेते निहता पूर्वमेवा निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयाद्रथं च कर्णं ततन्यान् अपि योधवीरान् मया हत्वां स्वं जहिमा व्यतिष्ठाः युद्धस्व जेतासि रणे सपत्नान् सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमाना किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतभीता प्रणम्य अर्जुना उवाच स्थाने ऋषिकेश तवा प्रकृत्या जगत् प्रहृष्यति अनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गा कस्माच्च तेनानमेरन् महात्मन् गरीयसे ब्रह्मणोऽप्याधिकत्रे अनन्तदेवेश जगन्निवासा त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवा पुरुषा पुराणा त्वमस्य विश्वस्य परं निदानं वेत्तासि वेद्यं च परं च धामा त्वया ततं विश्वमनन्तरूपो वायुर्यमो अग्निवरुणा शशाङ्का प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वं पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् अथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वा अनन्तवीर्यं मितविक्रमस्त्वं सर्वं समप्नोषि ततोऽसि सर्वः सकेति मत्वा प्रसवं यदुक्तं हे कृष्ण हे यादव हे सकेति अजानता माहिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावः सातम् असत्कृतोऽसि विहारशय्यासन भोजनेषु एको तवापि अच्युता तत्समक्षं तत्क्षामये त्वाम् अहमा प्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न त्वत्समोऽस्ति अव्यधिका कुतोऽन्यो लोकात्रयेऽप्या प्रतिमा प्रभावा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वाम् अहमेष मीढ्यं पितेव पुत्रस्य सखेव सख्युः प्रिया हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्राव्यथितं मनो मे तदेव मे दर्शया देवरूपं प्रसीद देवेश जगन्निवासा किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुम् अहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेदयज्ञादयनेर्न दानै न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपा शक्य अहं नृलोके द्रष्टुं त्वदन्येन न कुरु प्रवीरा मा ते व्यथा मा च विमूढभावो दृष्टा रूपं घोरमिद्रग्ममेदं रूपेत विप्रीत मना पुनस्त्वं तदेव मे रूपम् इदं प्रपश्य सञ्जय उवाच इत्यार्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेता प्रकृतिं गतः श्रीभगवानुवाच
सुदुर्दर्शम् इदं रूपं दृष्टवानसि यन्मम देव अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदेन तपसा न दानेन न चेज्यया शक्यम् एवं विदो द्रष्टुं दृष्टवानसि मां यथा वक्ष्या त्वनन्यया शक्या अहम् एवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परं तप मत्कर्मा कृत् मत्परमः मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः श्रीकृष्णार्पणमस्तु हरे कृष्ण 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 हरे हरे राम हरे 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 राम हरे हरे राम हरे राम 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 हरे कृष्ण माताजी। अथो द्वादशोऽध्यायः अर्जुनोवाच एवं सततयुक्ता ये भक्तास्त्वं पर्युपास्यते ये चाप्य अक्षरम् अव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मया एवस्य Hare Krishna Mataji, I'm at my workplace. So Can you be a little louder, Mataji? Yeah, sure Mataji. Yeah, Hare Krishna. Shri Bhagavanuvacha Maya evasya mano ye mam nityayukta upashyate Shraddhaya parupetesha te me yuktam matah ye tva aksharam anirityasham avyaktam parupashyate sarvatragam achintyam cha kuthastam achalam dhruvam सेनयां मे इन्द्रियाग्रमां सर्वत्र समबुद्धये ते परापनुवन्ति माम् एव सर्वभूताहिते रतः क्लेशोऽधिकातरस्तेषाम् एव अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देवावद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यासमत्परा अनान्येनैव योगेन मां ध्यायन्ता उपास्यते तेषाम् अहं समुद्धर्ता मृत्युसंसारसागरतः भवामि न चिरत्पार्थ मया एवष्यति चेतसां मया एव मन अधातस्व मयि बुद्धिं निवेशय निवशिष्यसि मय एव अतः ऊर्ध्वं न संशय अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो माम् इच्छापूतं धनञ्जय अभ्यासेऽप्यमसमर्थोऽसि मत्कर्मा परमो भव मदर्थमपि कर्माणि कुर्वान् सिद्धिम् अवाप्स्यसि। अतैतदप्यसक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञान अभ्यासात् ज्ञानात् ज्ञानं विशिष्यते ज्ञानात् कर्मफलत्यागात् त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कार समदुःखसुखक्षमी सन्तुष्टा सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्मद्भक्ता स मे प्रियः यस्मान्नो द्वितये लोको लोकान्नो द्वितये च यः हर्षामर्षभयोद्वेगैर्मुक्तयः स च मे प्रियः अनपेक्ष शुचिर्दक्षा उदासीनो गतव्यतः सर्वरम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोक्षति न काङ्क्षति शुभाशुभा परित्यागी भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च
तथा मानापमानयो शीतोष्ण सुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दासुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थितर्मतिर्भक्तिमामे प्रियो नरः ये तु धर्मामृतमिदं यथोक्तं परुपासते श्रद्धादानमत्परमा भक्तास्तेऽतीव मे प्रियः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः Hare ॐ Krishna, Hare श्रीकृष्णार्पणमस्तु। Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare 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 Rama, Rama Hare Hare, Hare Krishna, Rama Hare Rama Krishna, Hare Krishna Hare Krishna, Hare Hare, Krishna Rama Hare Hare Krishna Rama, Krishna Rama Rama Krishna Hare Hare Hare, Hare Hare Krishna, Rama Hare Hare Krishna, Rama Krishna Hare Hare, Rama Hare हरे कृष्णा। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। अथ त्रयोदशोऽध्यायः। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतत् वेदितुम् इच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमिथ्याभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञा इति तद्विदः। क्षेत्रज्ञं चापि मां विद्ये सर्वक्षेत्रेषु भारत क्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् यद्विकारि यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विद्यै पृथक् ब्रह्मसूत्रपदश्चैव हेतुमद्भिर्विनश्यते। महाभूतान्य अहङ्कारो बुद्धिराव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्च इन्द्रियगोचरः इच्छा द्वेषा सुखं दुःखं सङ्घाता श्वेतना धृतिः एतत् क्षेत्रं समासेन सविकारं उदावृतम् अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मा विनग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यो जरा व्याधे दुःखदोषानुदर्शनम् आसक्तिरनभिष्वङ्गः पुत्रदारा गृहादिषु नित्यं च समचित्वत्वम् इष्टानिष्टोपपत्तिषु मही चानान्ययोगेन भक्तिरव्याभिचारणे विविक्तादेशसेवित्वम् अरतिर्जन संसदे आध्यात्मज्ञाननित्यत्व तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानाय ततोऽन्यथा ज्ञेयं यत्तात् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्ता न सदुच्यते सर्वथा पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वथा स्मृतिमल्लोके सर्वमावृत्य तिष्ठते सर्वेन्द्रिया गुणाभासं सर्वेन्द्रिया विवर्जितम् आसक्तं सर्वभृश्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तादविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तं इव च स्थितं भूतभर्भुश्च च ज्ञेयं ग्रसिष्णु प्रभविष्णु च। हरे कृष्ण। ज्योतिषामपि तज्ज्योतिस्तमसा परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावाय उपपद्यते प्रकृतिं पुरुषं चैव विद्धि अनादि उभवपि
विकारांश्च गुणश्चैव विद्धि प्रकृतिसम्भवन् कार्यकारणकर्तृत्वे हेतुप्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदस्याद्यूनि जन्मसु उपदृष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहस्मिन् पुरुषः परः या एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मनमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये तु एवम् अजानन्तः श्रुत्वन्येभ्य उपासते तेऽपि चातितरं तेव मृत्युं श्रुतिपरायणः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यस्तु विनश्यन्तं या पश्यति न सा पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्ति आत्मानात्मानं ततो याति परं गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः या पश्यति तदात्मानम् अकारार्थं स पश्यति यदा भूता पृथग्भावम् एकस्तम् अनुपश्यति तथा एव च विस्तारं ब्रह्म सम्पद्यते तथा अनादित्वत् निर्गुणत्वत् परमात्मा अयमयवयः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वागतं सूक्ष्मात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तदात्मानोपलिप्यते यथा प्रकाशयते कृष्णं लोकामिमं ब्रवीः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूत प्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ओम तस्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः हरे कृष्ण हरे हरे कृष्ण कृष्ण हरे हरे राम हरे राम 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 हरे हरे राम हरे राम राम हरे हरे राम हरे राम राम हरे हरे Hare Krishna. Yes, Mataji. Hare Krishna. Dandavat pranam. Om Shri Paramatmane Namaha. Atha Chaturdasodhyayah. Shri Bhagavanuvacha. Param Bhuya Parvakshayami. Jnananam Jnanam Uttamam. Yad Gyatva Munyas Sarve. Param Siddhim Ito Gataha. Idam Jnanam Upasritya. Mam Sadharame Mahagataha. सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्ब्रह्म तस्मिन् गर्भं दधाम्यहं समवस्य सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्त्या सम्भवन्ति याः तासां ब्रह्म महद्योनिर् अहं बीजप्रदः पिता सत्त्वं रजस्त्वम् इति गुणाः प्रकृति संभवाः निबध्नन्ति महाबाहो देहे देहिनाम् अवयम् तत्र सत्त्वं निर्मलत्वात् प्रकाशम् अनामयम् सुखसंगेन बध्नाति ज्ञानसंगेन चानघ रजो रागात्मक विद्धि तृष्णा संग समुद्भवान् तन निबध्नन्ति कौन्तेय कर्म संगेन देहिनां तमस्तत्व अज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्निर्दावीः तने निबधन्ति भारत सत्वं सुखे संजायति रजा कर्मणि भारत ज्ञानम् आवृत्य तु तमः प्रमादे संजत्युतः
रजस्तमश्च विभूय सत्वं भवति भारत। रजसत्वं तमश्चैव तमसत्वं रजस्तथा। सर्वदारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्यात् विवृद्धि सत्वम् इति युत। लोभ प्रवृत्ति आरंभ कर्मणाम् असमः स्पृहा। रजस्येतानि जायन्ते विविधे भरतर्षभ। अप्रकाशो प्रकृतिश्च प्रमादो मोह एव च। तमसेतानि जायन्ते विविधे कुरु नन्दन। यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत्। तदोत्तमा विदात्म लोकान् अमलान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्म संगेषु जायते। तथा प्रलयस्तमसि मूढयोनिषु जायते। कर्मण सुकृतस्याहु सात्विकं निर्मलं फलम्। रजस्तु फलं दुःखम् अज्ञानं तमसः फलं। सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च। प्रमादे मोहौ तमसो भवतो ज्ञानम् एव च। ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः। जगन्य गुणवृत्तिस्थाः अधो गच्छन्ति तामसः। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेति मद्भावं सोऽधिगच्छति। गुणान्येतान् त्रिन् देहि देह समुद्भवान्। जन्म मृत्यु जरा दुःखे विमुक्तो मृतम् अश्नुते। अर्जुन उवाच करेलिङ्गैः स्त्रीन् गुणान्येतान् अतीतो भवति प्रभो। किम् आचारः कथं चैतान् त्रीन् गुणान् अतिवर्तते। श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहम् एव च पाण्डव। न दृष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति। उदासीनवदासीनो गुणस्य न विचाल्यते। गुणा वर्तन्ते इति एव योपतिष्ठति निर्निगते। समः दुःख सुख स्वस्थ समः लोष्ठास्मकाञ्चन। तुल्य प्रियो प्रियो धीरः तुल्य निन्दात्म संस्तुतिः। मान अपमानयोः तुल्यः तुल्यो मित्रापरिपक्षयोः। सर्वारं परित्यागी गुणातीतः स उच्यते। मां च यो विचारेण भक्ति योगेन सेवते। स गुणान् संतीत्यैतान् ब्रह्मभुवाय कल्पते। ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य वयस्य च। शाश्वतस्य च धर्मस्य सुखस्य च कान्तिकस्य च। ओम तत्सिति। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्णार्जुन संवादे गुणत्रय विभागो योगो नाम चतुर्दशोऽध्याय। श्री कृष्णार्पणमस्तु। हरे कृष्णा हरे कृष्णा हरे कृष्णा हरे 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 राम हरे राम हरे राम राम हरे राम हरे हरे राम हरे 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 कृष्ण राम हरे हरे राम कृष्ण राम राम कृष्ण हरे हरे। कृष्ण हरे हरे राम हरे हरे राम राम हरे राम The department. हरे कृष्ण माताजी। ओम श्री परमात्मने नमः। अथ पंचदोषाध्यायः पुरुषोत्तमयोगः। श्री भगवान् उवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृत्ता विषयप्रवालः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता नानिवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये यथ प्रवृत्ति प्रसृता पुराणी। निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञै गच्छन्त्यमूढा पदमव्ययं तत्।
न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धामा परमं मम। हरे कृष्ण। Hare Krishna. Who is next? Hare Krishna. Manoji, 1 second, Mataji. Kalpana Mataji, Hare Krishna. Yes, Mataji, I was not able to unmute. Hare Krishna. यतन्तो योगिनश्चैनं पश्यन्तात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त चेतसः यदादित्यगतं तेजः जगद्भाषयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहम् ओजसा पुष्णामि चौषधीः सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहम् आश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्य वेदान्तकृद्वेदविदेह चाहं द्वाविमौ पुरुषौ लोके शरश्चाक्षर एव च शरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभृति अव्यय ईश्वरः यस्मात् अक्षरम् अतीतोऽहम् अक्षराद् अपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो माम् एवमसम्मूढः जानाति पुरुषोत्तमं स सर्वविद् भजन्ति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघः एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। हरे कृष्णा Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, हरे Hare Rama, Hare Rama, हरे राम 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 हरे Krishna, हरे Hare Krishna, कृष्ण Krishna हरे Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Hare Hare. राम हरे Hare Krishna. Who is Hare starting? Krishna. Hare Krishna. Hare Krishna. Om Shri Paramatmane Namaha. Devasura Sambat Vibhoga Yogam Shodashodhyayam. Shri Bhagavanuvacha Abhayam Sattva Samshuddhi Jnana Yoga Vyavastiti Dhanam Damascha Yajnascha Swadhaya Stava Arjavam Ahimsa Satyam Akrodam Tyaga Shantiravaishunam Daya Bodhesha Luptam Madhavam Prirachaladlam Teja Kshamadhriti Saujam Adroho Nadimanida Bhavandi Sambadam Devi Abhijadasya Bharata Dambo Darpo Abhimanascha Krodha Parukshyameva cha Ajnanam cha Abhijadasya Partha Sambhadamasuri Devi Sambhat Vimokshaya Nibandaya Surimada Mashuja Sambhadam Devi Abhijadosi Pandavaha Daubhuda Sargaloke Asmin Deva Asuram Evacha Devo Vistarasha Prokta Asuram Partha Mesruno Pravartim cha Nivartim cha Janana Vidurasura न शौचं नाभिचाचारो न सत्यं तेषु विद्यते असत्यामप्रदिष्टं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणा
क्षयाय जगदोहिता काममाश्रित्य दुष्पूरं दम्भमानमदान्विता मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रतः चिन्ता अपरिमेयां च प्रलयान्तामुपाश्रितः कामो बभोगपरमाम् एतावदिति निश्चिता आशापाशैर्बन्धा कामक्रोधपरायणः ईहन्ते कामभोगार्थम् अन्येयानर्थसञ्चयान्। हरे कृष्ण। हरे कृष्ण। इदमत्या मया लब्धामिमं प्राप्स्ये मनोरथम् इदमस्ति तमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुर्हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽपि जनवानस्मि पुण्योऽस्ति सदृशो मया यच्चे दास्यामि मोदिष्य इत्यज्ञानविमोहिता अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धा धनमानमदानिता यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रतिशन्दोऽभ्यसूयगा तानहं दिशद क्रूरान् संसारेषु नराधमान् क्षिमाभ्या अस्रमा अशुभान् सुरीषेवा योनिषु आसुरी योनिमा बन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेया ततो यान्त्यतमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभा तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्त कौन्तेय तमोद्वारैस्त्रिभिर्नरा आचरत्यात्मना श्रेयस्ततो याति परां गतिम् य शास्त्रविधिमुत्सृज्य वर्तते कामकारता न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्माच्छास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितो ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे संवादिभागयोगो नाम षोडशोऽध्यायः। हरे कृष्णा हरे हरे कृष्णा कृष्णा हरे कृष्णा कृष्ण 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 कृष्णा देवी हरे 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 राम हरे हरे राम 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 हरे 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 राम Rama हरे Hare हरे Hare कृष्ण हरे कृष्ण कृष्ण हरे Krishna हरे Hare हरे कृष्ण Krishna राम हरे हरे राम हरे राम Hare हरे Rama हरे हरे Hare राम Rama हरे Hare राम Rama Rama Hare Hare Continue. नमो भगवते वासुदेवाय। सप्तशोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते सदयानिता तेषां निष्ठा कां कृष्णा त्वमाहो रजस्तमः। श्रीभगवानुवाच विविधा भवति श्रद्धा देहिनां स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यज्जहन्त स एव साम् यजन्ते स्वातिका देवान् यक्षरक्षांसि राजसः वेदान् भूदगणाचान्ये यजन्ते तामसाः जनाः अशास्त्रविहितं घोरं प्रबन्ध्येये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कस्य यन्दः शरीरस्थम् उदगाममचेदसः मां चैवान्धा शरीरस्थं तान् विद्यासुरानिश्चयान् आहारस्तवि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तदा दानं
तेषां भेदमिमं शृणु आयुसत्त्वाविनारोग्य सुखप्रीतिविवर्तनाः तस्यासिज्ञातस्थिरा हृद्या आहाराः स्वात्विके प्रियाः कण्डोमलवणात् तुष्णा तृष्णारुषाविताहिनः आहारराजसंश्रेष्ठाः दुःखशोकामयप्रदाः दादयामं गदारसं पूजितज्जुषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम् अपलां काङ्क्षिप्यज्ञोः विधिदृष्टो य युज्यते यष्टव्यमेवेदि मनः समाधाय स सात्विकाः अपि सन्धाय तु फलं तत्सार्थमपि चैव यत् युज्यते परतश्रेष्ठा तं यज्ञाभिद्धिराजसं विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसां च शारीरं तव उच्यते। हरे कृष्ण। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यद् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादसौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तवो मानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यद् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम् मूढग्राहेणात्मनो यद् पीठया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतम् दातव्यमिति यद्दानं दीयतेऽनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सत् इति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणानस्ते वेदश्च यज्ञाश्च विहिता पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दपार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुदं दत्तं तपस्तप्तं कृतं च यद् असत् इति उच्यते पार्थ न च तत्प्रेत्य नो इह ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। हरये कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे राम हरे राम हरे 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 कृष्ण कृष्ण हरे कृष्ण हरे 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 राम हरे राम राम हरे हरे कृष्ण कृष्ण हरे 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 राम राम हरे हरे। Yes, Hare Krishna, Kannada team. हरे कृष्ण माताजी। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय।
ॐ नमो भगवते वासुदेवाय। अथ अष्टदशोऽध्यायः मोक्षसन्न्यासयोगः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च कृषिकेश पृथक् केशिनिषूदनाम्। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणः। त्याज्यं दोषावदित्येके कर्म प्राहुर्मनीषिणः। यज्ञदानतपः कर्म नात्याज्यामिति चापरे। निश्चयं शृणु मे तत्रां त्यागे भरतसत्तमां। त्यागो हि पुरुषव्याघ्रं त्रिविधा सम्प्रकीर्तितः। यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। एतान्यापि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्यातु सन्न्यासं कर्माणो नोपपद्यते मोहात् तस्य परित्यागं तामस परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सा कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियेतर्जुन सङ्गं त्यक्त्वा फलं चैव सा त्यागः सात्विको मतः। न द्वेष्ट्या कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वा समाविष्टो मेधावी छिन्न संशयः। हरे कृष्ण। धन्यवाद माताजी। हरे कृष्ण। न हि देहामृता शक्यं यस्तु कर्माण्यशेषतः यस्तु कर्मफलत्यागी स त्यागीत्यभिधीयते। अनिष्टं मिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्या त्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतां ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथक्विदं विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम्। शरीरावाग्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैतस्य हेतवः तत्तैवं सति कर्तारम् आत्मानं केवलं तु या पश्यत्या कृतबुद्धित्वात् न सा पश्यति दुर्मति। यस्य नाहं कृतो भावो बुद्धिर्यस्य न लिप्यते अत्वापि स इमां लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधा कर्म संग्रह। ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदता प्रोच्यते गुणसंख्याने यथा वशृणुतान्यपि सर्वभूतेषु येनैकं भावम् अव्ययं मीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। हरे कृष्ण। हरे कृष्ण। पृथक्त्वेन तु यत् ज्ञानं नानाभवन् पृथक्विदान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। यत्तु कृष्णवतेकस्मिन् कार्यशक्तम् अहैतुकम् अतत्त्वहर्ता वा तल्पं च तत्तामसम् उदावृतम्।
नियतं सङ्घरयितम् आहारागद्वेषता कृतम् अपलप्रेप्सून कर्म यत्तत् सात्विकम् उच्यते यत्तु काम ईप्सून कर्म साहङ्कारेण वा पुनः क्रियते बहुलाहायसं तद्राजसम् उदाहृतम् अनुबन्धं क्षयम् हिंसम् अनापेक्ष च पौरुषम् मोहात् आरभ्याते कर्म यत्तत् तामसमुच्यते मुक्तसंगा अनपवादी धृति उत्साह समान्विता सिद्धि आसिद्ध्यो निर्विकार कर्त सात्विका उच्यते रागी कर्मापला प्रेप्सो मुक्त हिंसा आत्मका असुचि हर्ष शोक अन्विता कर्ता राजसा परिकीर्तिता आयुक्ता प्राकृता स्तब्धा शटा नैष्कृतिका आलसा विषादि दीर्घा सूत्री च कर्ततामसा उच्यते बुद्धे भेदं धृते च एव गुणता त्रिविधं शृणु रोचमान्यम् अशेषेण पृथक्त्वेन धनञ्जय प्रावृत्तिं च निवृत्तिं च कार्यः कार्ये भय अभये बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ सात्विकी। हरे कृष्ण। Hare Krishna. Yeah. ओदला माताजी। यया धर्ममधर्मं च कार्यं च कार्यमिव च अयर्थवत्। हरे कृष्ण माताजी। हरे कृष्ण। नीवल्ल लता शशिकुमार माताजी। ओके माताजी। Where are you? ಇಲ್ಲ ಬಬಲು. Lata Shashikumar Mataji, hand raise. She is there, but then she's not unmuting. Where is she? Okay, let her continue, Mataji. Okay, next. ಹರೇ ಕೃಷ್ಣ ಅನ್ಮ್ಯೂಟ್ ಆಗ್ತಿರ್ಲಿಲ್ಲ, ಸಾರಿ. ಓಕೆ ಓಕೆ ಓಕೆ. ಯಯಾ ಧರ್ಮಮಧರ್ಮಂ ಚ ಕಾರ್ಯಂ ಚ ಕಾರ್ಯಮೇವ ಚ ಅಯತಾವತ್ ಪ್ರಜಾನಾತಿ ಬುದ್ಧಿಃ ಸಾ ಪಾರ್ಥ ರಾಜಸಿ ಅಧರ್ಮಂ ಧರ್ಮಮಿತಿ ಯಾ ಮನ್ಯತೆ ತಮಸಾವೃತ ಸರ್ವಾರ್ಥಾನ್ ವಿಪರೀತಾಂಶ್ಚ ಬುದ್ಧಿಃ ಸಾ ಪಾರ್ಥ ಸಾಮಸಿ ಧೃತ್ಯಾ ಯಯಾ ಧಾರಯತೆ ಮನಃ ಪ್ರಾಣೇಂದ್ರಿಯ ಕ್ರಿಯಾಃ ಯೋಗೇನ ವ್ಯಭಿಚಾರಿಣ್ಯ ಧೃತಿಃ ಸಾ ಪಾರ್ಥ ಸಾತ್ವಿಕಿ ಯಯಾ ತು ಧರ್ಮ ಕಾಮಾರ್ಥಾನ್ ಧೃತ್ಯಾ ಧಾರಯತೆ ಅರ್ಜುನ ಪ್ರಸಂಗೇನ ಫಲಾಕಾಂಕ್ಷಿ ಧೃತಿಃ ಸಾ ಪಾರ್ಥ ರಾಜಸಿ ಯಯಾ ಸ್ವಪ್ನಂ ಭಯಂ ಶೋಕಂ ವಿಷಾದಂ ಮದಮೇವ ಚ ನ ವಿಮುಂಚತಿ ದುರ್ಮೇಧಃ ಧೃತಿಃ ಸಾ ಪಾರ್ಥ ತಾಮಸಿ ಸುಖಂ ತ್ವಿದಾನೀಂ ತ್ರಿವಿಧಂ ಶೃಣು ಮೇ ಭರತರ್ಷಭ ಅಭ್ಯಾಸಾದ್ರಮತೆ ಯತ್ರ ದುಃಖಾಂತಂ ಚ ನಿಗಚ್ಚತಿ ಯತ್ತದಗ್ರೆ ವಿಷಮಿವ ಪರಿಣಾಮೇ ಅಮೃತೋಪಮಂ ತತ್ಸುಖಂ ಸಾತ್ವಿಕಂ ಪ್ರೋಕ್ತಂ ಆತ್ಮಬುದ್ಧಿ ಪ್ರಸಾದಜಂ ವಿಷಯೇಂದ್ರಿಯ ಸಂಯೋಗಾತ್ ಯತ್ತದಗ್ರೆ ಅಮೃತೋಪಮಂ ಪರಿಣಾಮೇ ವಿಷಮಿವ ತತ್ಸುಖಂ ರಾಜಸಂ ಸ್ಮೃತಂ ಯದಗ್ರೆ ಚಾನುಬಂಧೆ ಚ ಸುಖಂ ಮೋಹನಮಾತ್ಮನಃ ನಿದ್ರಾಲಸ್ಯ ಪ್ರಮಾದೋತ್ಥಂ ತತ್ತಾಮಸಮುದಾಹೃತಂ ನ ತದಸ್ತಿ ಪೃಥಿವ್ಯಾಂ ವಾ ದಿವಿ ದೇವೇಷು ವಾ ಪುನಃ ಸತ್ವಂ ಪ್ರಕೃತಿರ್ಜೈರ್ಮುಕ್ತಂ ಯದೇಭಿ ಸ್ಯಾತ್ರಿಭಿರ್ಗುಣೈಃ. ಹರೇ ಕೃಷ್ಣ. ಧನ್ಯವಾದಗಳು. ಕವಿತಾ ಮಾತಾಜಿ. न तदस्ति पृथिवीव्यां वा दिवि देवेषु न पुनः सत्वं प्रकृतिजैर्मुक्तं यदेभि सात्विभिर्गुणैः ब्राह्मण क्षत्रियविषां शूद्राणां च परन्तपा कर्माणि प्रविभक्तानि स्वभावा प्रभवै गुणैः क्षमादमस्तपः शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतिर्द्राक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम्
कृषिगोरक्षवाणिज्यं वैश्यकर्मा स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मणभिरतः संसिद्धिं लभते नरः स्वकर्मानिरतः सिद्धिं यथा विदन्ति तच्छृणु यतः प्रवृत्तिभूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यश्च सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषामपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धि सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्मा तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा। हरे कृष्ण। बुद्ध्या विशुद्ध्या युक्तः धृत्य आत्मानं नियम्य च शब्दादीन विषयं त्वक्ता रागद्वेषो प्रदर्श्य च विविक्तसेवी लग्वासी यत्वाक्काय मानसः ध्यानयोगो परो नित्यं वैराग्यं समुपाश्रितः अहंकार बलं दर्पं कामं क्रोधं परिग्रहणं विमुच्य निर्ममः शांतो ब्रह्म भूय कल्पते ब्रह्मभूत प्रसन्नात्मा न शोचति न कांक्षति समः सर्वेषु भूतेषु मद्भक्ति लभते परम भक्तमामभिजानाति यावान् याचस्मि तत्त्वतः ततो मां तत्त्वतो ज्ञाता विशते तदनन्तरं सर्वकर्माणपि सदा कुर्माणो मद्वप्राशय मत्प्रसादात् अवाप्नोति शाश्वतं पदम् अव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगम् उपाश्रित्य मुच्चितः सततं भव मुच्चितः सर्वदुर्गाणि मत्प्रसादात् परिष्यसि अतः चेतम् अहंकारात् न प्रयोष्यति विनक्ष्यसि यद् अहंकारम् आश्रित्यं न योत्सो इति मनसे मिथ्य एषं व्यवसायते प्रकृतिः त्वं नियक्ष्यसि स्वभावचेन कौन्तेय निबन्धः स्वेन कर्मणः कर्मं तु इच्छसि यत् मोहता करिष्यसि वचित् वशु अपि तत्। हरे कृष्ण माताजी। हरे कृष्ण। ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रमयान् सर्वभूतानि यन्त्ररूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमज्ञातं गुह्यात् गुह्यतरं मया विमृशे तदशेषेण यतेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमौ वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैससि सत्यन्ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपाप्येभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न शुश्रूषवे वाचं न चो मायोऽभ्यसूयति यैमां परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः न च तस्मान्मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि
अद्येष्यन्ते च यहिमान् धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामि मे मतिः श्रद्धवाननसूयश्च ಹರೇ ಕೃಷ್ಣ ಪ್ರಭುಜಿ. ಶೃಣುಯ. ನೆಕ್ಸ್ಟ್ ಇನ್ನೊಬ್ಬರಿಗೆ. ಧನ್ಯವಾದಗಳು. ನೆಕ್ಸ್ಟ್ ಇನ್ನೊಬ್ಬರಿಗೆ. ಅರ್ಚನಾ ಮಾತಾಜಿ. हरे कृष्ण। श्रद्धायान्वाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभां श्लोकान् प्राप्नुयात् कर्म पुण्यकर्मणात् कश्चिदेतच्छुदं पार्थं त्वयैकाग्रेण चेतसां कश्चिदज्ञानसम्मोहं प्रणश्यस्ते धनञ्जयः। अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्धां तत्प्रसादान्मयाच्युतः स्थितोऽस्मि गतसन्देहं करिष्ये वचनं तवः। संजय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनां संवादः मिममश्रोषो मद्भुतं रोमहर्षणं व्यासः प्रसादः वासप्रसादाच्युतः वानेतद् गुह्यमहं परं योगं योगेश्वरात् कृत्स्नां त्याक्षाक्षतयतः स्वयं राजन् संस्कृतः संस्कृत्या संवादमिममद्भुतं केशवार्जुनयो पुण्यं हृष्यामि च मुहुर्मुहुर् तच्च संस्कृत्य संस्कृत्य रूपमत्युद्भवतं हरेर् विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्ममः यत्र योगेश्वरः कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम यत्र योगेश्वरः कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अष्टादश संन्यास मोक्ष संन्यास योगो नामः अष्टादशोऽध्यायः संपूर्ण। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण कृष्ण हरे राम हरे राम हरे हरे। Thank you all so much for active participation. And but we'll all chant together Hare Krishna Maha Mantra 3 times. Hare Krishna. Can someone unmute everyone? Yes, Mother. Mute. Hare Krishna हरे कृष्ण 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 हरे हरे राम राम हरे राम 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 हरे हरे Hare कृष्ण हरे राम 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 हरे हरे राम हरे हरे राम राम कृष्ण हरे कृष्ण राम राम हरे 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 Namo Govinda Govinda Hare Hare. Thank you, Mataji. Thank you to हरे all of हरे you. हरे Krishna हरे Hare कृष्ण Rama कृष्ण Rama Hare Rama. हरे Krishna. Thank you, thank you, devotees. Hare Krishna. We'll end the Mataji, session, would you like Mataji. to share? Yes, Mataji. Yes, Mataji. Hare Regarding the Krishna. donation, would you like to please share a few words, Mataji? What, Mataji? 1 minute. I'll just stop. Regarding donation towards Bhagavad Gita institution. Yeah, you can say Mataji. You please. No, Mata, you please. The donation, we're all admins only, no? I think they will be actively participating in the this donation, as well as kindly join all the yatras. Whoever is able to join, but it depends on your health also. Just see to it that you all participate in the yatras so that, you know, the other devotees will get motivated wherever you are attached to. जो भी group में आप हो, जो भी मतलब class में आप admin हो, उसमें like when you people participate as an admin teachers हम participate करेंगे, हम तो like you know we are all like leaders, okay? तो ये leader जो करते हैं वो बाकी लोग follow करते हैं, like we have in Bhagavad Gita also. What is that? Forgot the starting.
Tattateve jano, what is that starting? प्रमाणं Forgot. What is that? वर्तते. What is that starting? क्या word में भूल गई? Yes. कविता माता जी, unmute कर लो उनको. हरे कृष्णा. यद्यदादरति श्रेष्ठ स यत् प्रमाणं कुरुते यद्यद आचरति श्रेष्ठ, यानी हम जैसे as a leader, no, as a admin also we are all leaders only. Admins and teachers, we are all taking good, we are doing seva. So as we do, the other devotees will also follow our footsteps. So let us take a bold step of, already you people are doing sevas, and kindly, do some donation as little as, all the other schemes, small schemes are there. And then Yatra also you all can join. Okay, thank you for active participation. You all can join, if anybody is not well versed with that chanting of Bhagavad Gita shlokas, you can join Krishnan Prabhuji's class, as well as Krishnaveni Mataji's class is also going on for shlokas, bhajans and all. You all can participate and, take advantage of the class. You can find out the information from your group, from your class. Many people are already into such groups. So you can improve your recitation also. Hare Krishna. Hare Krishna, Mataji. Thank you, Mataji. At the end, Mataji. Yes, Mataji. Hare Krishna. Hare Thank you.